क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनगादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रवेदिरे मारुतमन्दिरेश। क्रमेण सर्गे परिवर्धमाने कदा अपि दिव्याः सनगादयः ते भवद् विलोकाय विकुण्ठलोकं प्रवेदिरे मारुत मन्दिरेश। मनोज्ञनैश्रेयसकाननाद्यैरनेकवाबीमणिमन्दिरैश्च अनोपमं तं भवदो निकेतं मुनीश्वरा प्रापुरदीदगच्छा। मनोज्ञनैश्रेयस काननाद्यैः अनेक वाबी मणिमन्दिरैः च अनोपमं तं भवदः निकेतं मुनीश्वराः प्रापुः अदीद कक्ष्याः। भवद्दिदृक्षून् भवनं विविक्षून् द्वास्तौ जयस्तान् विजयोऽप्यरुन्दां तेषां च चित्ते पदमापकोप सर्वं भवल्प्रेरणयैव भूमन्। भवद्दिदृक्षून् भवनं विविक्षून् भवद्दिदृक्षून् भवद्दिदृक्षून् भवनं विविक्षून् द्वास्तौ जयः तान् विजयः अपि अरुन्तां तेषां च चित्ते पदम् आपकोप सर्वं भवत्प्रेरणया एव भूमन्। वैकुण्ठलोकानुजितप्रजेष्टौ कष्टौ युवां दैत्यगतिं भजेदम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमदुस्तान्। वैकुण्ठलोक अनुजित प्रजेष्टौ कष्टौ युवां दैत्यगतिं भजेदम् इति प्रशप्तौ भवद् आश्रयौ तौ हरिस्मृतिः नः अस्तु इति नेमदुः तान्। तदेतदाज्ञाय भवानवाप्त सहैव लक्ष्म्या बहिरम्बुजाक्षा गगेश्वरां सार्पितचारुबाहुरानन्दयंस्तानभिराममूर्त्या। तद् एतद् आज्ञाय भवान् अवाप्तः सः एव लक्ष्म्या बहिः अम्बुजाक्ष गगेश्वरां स अर्पितचारुबाहुः आनन्दयन्तान् अभिराममूर्त्या। प्रसाद्य गीर्भिस्तुवदो मुनीन्द्रानन्यनाथावदपार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्मामुपेदमित्यात्तकृपं न्यगादि। प्रसाद्य गीर्भिः स्तुवदः मुनीन्द्रान् अनन्यनादौ अद पार्षदौ तौ संरम्भयोगेन भवैः त्रिभिः माम् उपेतम् इति आत्तकृप न्यगादीः। त्वदीयभृत्यावदकाश्यपात्तौ सुरारिवीरावुदितौ सन्ध्यासमुत्पादनकर
कष्टचेष्टौ यमौ जलोगस्य यमाविवान्यौ त्वदीय भृत्यौ अद काश्यपादौ सुर अरिवीरौ उदितौ दिदौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमौ इव अन्यौ हिरण्यपूर्वकशिबुः किलैः परो हिरण्याक्ष इति प्रदीद उभौ भवन्नादमशेषलोकं रुषा निरुन्दां निजवासनान्दौ हिरण्यपूर्वः कशिबुः किल एकः परः हिरण्याक्षः इति प्रदीदः उभौ भवन्नादम् अशेषलोकं रुषा निरुन्दां निजवासनान्दौ तयोर्हिरण्याक्ष महासुरेन्द्रो ऋणाय धावन्ननवाप्तवैरी भवल्प्रियांष्मां सलिले निमज्य चचार गर्वादिनदन् गदावान् तयोः हिरण्याक्ष महासुरेन्द्रः रणाय धावन् अनवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशाद् सदृशं भवन्तं निशम्य बभ्राम गवेषयं त्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्दिरोगान् मरुदालयेश ततः जलेशाद् सदृशं भवन्तं निशम्य बभ्राम गवेषयन् त्वां भक्तैकदृश्यः सः कृपानिधे त्वं निरुन्दिरोगान् मरुदालयेश